इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललितमोहनः तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी मुद्रा योजनायाः दशाब्दपूर्तौ उक्तवान् यत् योजनेषा उद्यमिनां सशक्तकरा एका जागृता क्रान्ति अस्तीति। प्रधानमन्त्रिणा दुबई देशस्य युवराजेन प्रिंस शेख हमदान इत्यनेन सह मेलनं कृतं। भारत यूएई इत्येतयोः सम्बन्धान् सुदृढीकरणे दुबई इति क्षेत्रस्य महत्वपूर्णा भूमिका अस्तीति च तेन प्रख्यापितम्। जम्मूकश्मीरे त्रिभिः अन्यैः राजनीतिकसङ्गठनैरपि पृथक्तावादिना हुर्रियत कॉन्फ्रेंस इत्यनेन आत्मानं पृथकीकृतं। गृहमन्त्री अमितशाहश्च अस्य पदक्षेपस्य स्वागतम् अकरोत्। सर्वकारेण एकं राज्यम् एकम् आरआरबी इति नीत्यनुसारं 26 क्षेत्रीय ग्रामीण वित्तकोषाणां विलयस्य घोषणा कृता। चीनदेशेन अमेरिकादेशस्य राष्ट्रपतिनः ट्रम्पस्य 50% अतिरिक्त टैरिफ इत्यस्य घोषणां बलात् भयोत्पादनस्य नीतिः अस्ति इति उक्तम्। अपि च IPL 20-20 इति क्रिकेट स्पर्धायां लखनऊ सुपर जायंट्स इति दलेन आतिथ्यधायिनः कोलकाता नाइट राइडर्स इति दलस्य पुरतः 38,200 धावनाङ्कानां लक्ष्यं समुपस्थापितमस्ति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री मुद्रा योजना इत्यस्याः 10 वर्षपूर्त्यवसरे श्रीमोदी उक्तवान् यत् अनया योजनया अनेकेषां जनानां स्वप्नानि पूर्णानि जातानि। प्रधानमन्त्री प्रोक्तवान् यत् देशे मुद्रा योजनायाः लाभार्थिनः 50% अनुसूचितजातीयाः जनजातयः अन्ये च पश्चवर्ती वर्ग समुदायाः च सन्ति। स अवदत् यत् अस्याः योजनायाः 70% लाभार्थिनः महिलाः सन्ति। प्रधानमन्त्री स्वनिवासस्थाने योजनायाः लाभार्थिभिः सह परिचर्चां कृतवान्। सः अवदत् यत् मुद्रा योजना इत्यनया असङ्ख्यजनेभ्यः स्वस्याः उद्यमशीलतायाः कौशलं प्रदर्शयितुम् अवसराः प्रदत्ताः। लाभार्थिभिः सह वार्तालापसमये प्रधानमन्त्रिणा उक्तं यत् देशस्य यूनां कृते साहसं दातुम् एषा मुद्रा योजना आरब्धा इति। स अवदत् यत् यूनां वृत्त्यर्थं तान् आत्मविश्वासेन च पूरयितुम् अस्याः योजनायाः उद्देश्यं वर्तते। हमारे देश में बहुत कम लोग हैं जिनको इन चीजों की समझ है कि साइलेंटली कैसे रिवॉल्यूशन हो रहा है, लेकिन आज भारत का युवा, उसके पास जो एंटरप्रेन्योर स्किल है, अगर उसको हैंड होल्डिंग हो जाए, थोड़ी उसको मदद मिल जाए तो बहुत बड़े परिणाम लाता है। और इस मुद्रा योजना में किसी सरकार के लिए भी ये आंख खोलने वाला विषय है। ये सबसे ज्यादा लोन के लिए अप्लाई करने वाली महिला है, सबसे ज्यादा लोन प्राप्त करने वाली महिला है और सबसे जल्दी रिपेमेंट करने वाली भी महिला है। यानी ये एक नया क्षेत्र विकसित भारत के लिए जो संभावना है ना, वो इस शक्ति में पड़ी हुई है, वो दिखाई दे रहा है। और बिना गारंटी को आपको पैसा मिलना, और मैं चाहता हूं कि मेरे देश के नौजवान ज्यादा से ज्यादा इस क्षेत्र में आए। आप देखिए 33 लाख करोड़ रुपया ये देश के लोगों को बिना गारंटी दे दिए गए हैं। अस्मिन् अवसरे लाभार्थिनः प्रधानमन्त्रिणे स्वस्याः उद्यमशीलतायाः अनुभवान् अवदन्। प्रधानमन्त्री मुद्रा योजना सूक्ष्म लघु उद्यमवर्गीय जनेभ्यः 20 लक्षरूप्यकाणि यावत् ऋणं प्रददाति। विगत 10 वर्षेषु अस्याः योजनायाः अन्तर्गतं 52 कोट्यकेभ्यः अधिकजनेभ्यः ऋणं स्वीकृतम् इति। विदेशमन्त्रिणा डॉ सुब्रह्मण्यम जयशंकरेण दुबई भारतयोर्मध्ये सम्बन्धान् वर्धनम् उद्दिश्य दुबई नरेशस्य सुतेन शेख हमदान बिन मोहम्मद अल मखतूम इत्यनेन सह मेलनं कृतम्। दुबई इति क्षेत्रस्य युवराजेन यो हि तत्रत्यः उपप्रधानमन्त्री रक्षामन्त्री चाप्यस्ति। सम्प्रति द्विदिवसीयायां भारतयात्रायां नवदिल्लीं सम्प्राप्तोऽस्ति। युवराजत्वेन एषा तस्य प्रथमा आधिकारिकी भारतयात्रा अस्ति। प्रधानमन्त्रिणा नरेन्द्र मोदिना तस्य मध्याह्नभोजनस्य आयोजनं विहितं। प्रधानमन्त्रिणा दुबई देशस्य युवराजेन प्रिंस शेख हमदान इत्यनेन सह मेलनं कृतं। भारत यूएई इत्येतयोः सम्बन्धान् सुदृढीकरणे दुबई इति क्षेत्रस्य महत्वपूर्णा भूमिका अस्तीति च तेन प्रख्यापितम्। युवराजः अद्य सन्ध्यायां मुम्बई नगरं प्रति प्रस्थास्यति, यत्र सः उभयोर्देशयोः शीर्षोद्यमिभिः समं चक्रमञ्ची उपवेशने प्रातिभाग्यं विधास्यति। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते।
सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रपतिः द्रौपदी मुर्मुः निज पुर्तगालदेशस्य यात्रायाः द्वितीयान्तिमे च दिवसे प्रधानमन्त्रिणा लुईस मोरे नेग्रो वर्येण सह मेलनं विहितवती। ध्यातव्यमस्ति यत् राष्ट्रपतिः द्रौपदी मुर्मु ह्यः लिस्बन नगरे राष्ट्रपतिना मार्सेलो रेबेला वर्येण सह प्रतिनिधिमण्डलीस्तरीय परिचर्चां विहितवती। पुर्तगालस्य असेम्बलिया दा रिपब्लिका इति संसदः अध्यक्षः राष्ट्रपतेः द्रौपदी मुर्मु वर्यायाः स्वागतम् अकरोत्। सममेव सा गार्ड ऑफ ऑनर इति सम्मानम् अपि उपलब्धवती। सा असेम्बलिया दा रिपब्लिका इति संसदा सभापतिना जोस पेड्रो एगुइर ब्रैंको इत्यनेन सह परिचर्चाम् अपि विहितवती। विदेश मन्त्रालयस्य आधिकारिक प्रवक्तानुसारम् उभयोः पक्षयोः सम्बन्धान् सुदृढीकरणेति विषये परिचर्चा सञ्जाता। केन्द्रीय गृहमन्त्री अमित शाह अद्य श्रीनगरस्य राजभवने उच्चस्तरीयोपवेशनस्य आध्यक्षम् अकरोत्। अस्मिन्नोपवेशने जम्मूकश्मीरे चलायमानानां विकासपरियोजनानां प्रगतीनां समीक्षां व्यदधात्। अस्मिन् उपवेशने उपराज्यपालः मनोज सिन्हा, मुख्यमन्त्री उमर अब्दुल्ला, अन्ये च गणमान्यजनाः समुपस्थिताः आसन्। ध्यातव्यमस्ति यत् जम्मूकश्मीरे त्रिभिः अन्यैः राजनीतिकसङ्घटनैरपि पृथक्तावादिना हुर्रियत कॉन्फ्रेंस इत्यनेन आत्मानं पृथकीकृतम्। गृहमन्त्री अमित शाह अस्य पदक्षेपस्य स्वागतम् अकरोत्। कृषक कल्याण मंत्री शिवराज सिंह चौहानः इस्राएल देशस्य कृषिमन्त्री अवीदी खतेरः इत्येताभ्याम् अद्य नवदिल्ल्यां कृषिक्षेत्रेषु द्विपक्षीय सहयोगाधारितेषु सन्धिपत्रेषु हस्ताक्षरे विहिते। श्री चौहानेन सम्मेलनमिमं सम्बोधयता प्रोक्तं यत् इस्राएल भारतयोर्मध्ये द्विपक्षीय सहयोगाग्रे वर्धमानः अस्तीति। तेनोक्तं यत् उभावपि देशौ कृषि नवाचार जल प्रौद्योगिकी आदिषु क्षेत्रेषु औत्कृष्ट्यं सहयोगं विदधत। तेनोक्तं यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः नेतृत्वे प्रशासनं लघुकृषकेभ्यः कृषिम् इतोप्यधिकतया लाभकरं कर्तुं प्रयासरतमस्ति। R&D के क्षेत्र में हमारे वैज्ञानिक ICR के माध्यम से और मसाब जो इजराइल की संस्था है जो काम कर रहे हैं, तो एक दूसरे के साथ मिलके हम और कैसे बेहतर काम कर सकते हैं ताकि आने वाले समय में जो फूड सिक्योरिटी की एक चुनौती है हम सबके सामने, पूरी दुनिया के सामने, उसका हम मुकाबला कर सके मिलकर। जलवायु अनुकूल कृषि, क्लाइमेट चेंज के खतरों को कम करके हम कैसे ऐसे सीड्स का, ऐसे बीज का निर्माण कर सकते हैं जो बढ़ते हुए तापमान में भी क्लाइमेट चेंज के खतरों को कम करके उत्पादन बढ़ा सके। पेट्रोलियम अथ प्राकृतिक गैस इत्यस्य मन्त्री हरदीप सिंह पुरी इत्येषः अमेरिकादेशेन योजितानां टैरिफ इत्येतेषां प्रत्युत्तरे उक्तवान् यत् विषयेऽस्मिन् सावहितमनसा विश्लेषणस्य आवश्यकता अस्ति। अद्य नवदिल्ल्यां वार्ताहरैः सह भाषमाणेन मन्त्रिणा प्रोक्तं यत् सहसा विदधीत न क्रियाम् इत्यनुसारं पूर्वं टैरिफ इति विषये का प्रगतिः भविष्यतीति विचारणीयमस्ति। Tariffs have various functions, and when one country imposes tariffs on the other, it has an effect which is like a revenue, it can have a trade distinct effect. Abhi the process has just begun. Alright, we need to have patience. It's not something like where you see a picture on the wall and immediately try to take shooting at it. And certainly on a important issue which involves India's largest trading partner, okay, and where economic interests are concerned, we are talking about major things. I think we should exercise both circumspection and understanding and allow the situation to evolve. सर्वकारेण एकं राज्यम् एकं RRB इति नीत्यनुसारं 26 क्षेत्रीय ग्रामीण वित्तकोषाणां विलयस्य घोषणा कृता। चीनदेशेन अमेरिकादेशस्य राष्ट्रपतिना डोनाल्ड ट्रम्प इत्यनेन चीनदेशीय वस्तुषु योजितस्य 50% टैरिफ इत्यस्य विषये तीव्रा कठोरा च प्रतिक्रिया प्रदत्ता अस्ति। अपि च IPL 20-20 इति क्रिकेट स्पर्धायां लखनऊ सुपर जॉयंट्स इति दलेन आतिथ्यधायिनः कोलकाता नाइट राइडर्स इति दलस्य पुरतः 38,200 धावनाङ्कानां लक्ष्यं समुपस्थापितमस्ति इति वार्ताः।